श्री कालाश्मी महात्म्यम अद प्रथमोध्यायः 120 श्लोकम् अगमर्षण मन्त्रैस्तु शिवं ध्यात्वा शिवामपि निर्वर्त्य विधिना स्नानं नित्यकृत्यं विधाय च श्रीमतो विश्वनाथस्य सन्निधिं प्राप्य भक्तितः न्यायेन शास्त्रेणोक्तेन पञ्चशुद्धिमकुर्वत ज्योतिर्मयं महालिङ्गं पञ्चगव्यपुरश्शरैः पञ्चामृतैः च रत्नोदैः पुष्पोदैर्गन्धदोयकैः स्थापितैः स्वर्णकलशैः स्वर्धूनीजलपूरितैः अष्टोत्तरसहस्रैः च पूर्चवस्त्रादिसंयुतैः श्रवणोक्तविधानेन क्षीरादिद्रव्यसंयुतैः अभिषिच्य दशैकञ्च वारं भूजान्तरान्तरं संवृज्य शुभ्रवस्त्रेण महालिङ्गं सपीदकं दिव्यगन्धेन शालिभ्य पुष्पैः नीलोद्बलादिभिः धूपैर्दीपैरनेकैश्च नैवेदैश्च महत्तरैः नीराजनैः विचित्रैः च सम्भोज्य परमेश्वरं विभज्य पञ्चवक्त्रैः च भोजयित्वा पिनाकिनं श्रीमत्पञ्चाक्षं मन्त्रं सतारं सर्वसिद्धिदं सर्वमन्त्रवरं नित्यं सदरुद्रीयमध्यकम् अचित्रा सर्वपाभग्नं भोगतं भोगकामिनां मुमुक्षूणां मुक्तिदश्च जपित्वा तु सहस्रकं शान्तं यान्तं त्रिरुच्चार्य प्रणवेन षडक्षरं जपित्वा सकलीकृत्य शाम्बं ध्यात्वा सदाशिवम् दारं महामनुर्यत्र वियत्पञ्चाक्षराण्यपि प्रोचुर्चैष समं सर्वे वसिष्ठाद्या मुनीश्वराः अधा विराजिद्विश्वेशो मनोवाचामगोचरः सर्वज्ञ सर्वकः सर्वभूतहितो रतः अनादिसच्चिदानन्द लक्षण शाम्ब ईश्वरः तं दृष्ट्वा विस्मितामा सर्वे वसिष्ठाद्या मुनीश्वराः जयघोषं पुरस्कृत्य प्रणिबध्य पुनः पुनः स्तोतुमारेभिरे सर्वे भक्त्या वनगन्धराः मुनयसि विश्वनाथस्तुतिः नमस्ते देवदेवेश नमस्ते जगदाम्बते नमस्ते चन्द्रचूडाय नमस्ते शूलधारिणे नमस्ते कालकालाय नमस्त्रैलोक्यधारिणे नमस्ते वेदविद्याय नमस्ते पुण्यमूर्तये नमस्ते ब्रह्मरूपाय नमस्ते विष्णुरूपिणे नमस्ते रुद्ररूपाय नमः ईश्वररूपिणे नमः शिव सदाशिवायास्तु नमः परशिवाय ते नमो देवाय महते मंगलाय महात्मने नमः पद्मधराजेन्द्र कन्यकापतये नमः योगानन्दाय योगाय योगिनापतये नमः प्राणायामरधानान्दु प्रत्यक्षाय नमो नमः विश्वाय विश्वनाथाय विश्वाधाराय ते नमः नमो भक्तभयच्छेद कारणाय अमलाय ते नमस्ते रुद्रभगवन् मन्यवे देशेशवे नमः नमस्ते धन्विदे दुभ्यं बाहुभ्यामुदते नमः नमस्ते हरिकेशाय बद्धीनामदये नमः पुष्टाणापदये दुभ्यं नमस्ते परमात्मने नमः शिवाय तथा साक्षिदाय विनष्टदोषाय गुणानवाय विमुक्तमार्ग प्रतिबोधनाय देवादिदेवाय नमः शिवाय इति सुत्वा विश्वनाथं वसिष्ठाद्यत्यबोधनाः प्रणेमुर्दण्डव भूमौ भक्त्या परमया युताः अध विश्वेश्वरो देवस्तान् विलोक्य मुनीश्वरान् रागगम्भीरया वाचा भगवान् करुणानिधिः प्रसन्नोऽस्मि मुनिश्रेष्ठा भक्त्या सहस्रेण सुव्रताः परं वेदान्तविज्ञानं कैवल्यप्राप्तिसाधनं भवतां भवतु प्राज्ञा भवदुःखनिवर्तये पठति श्रद्धया यस्तु नित्यं सहस्रं भवत्कृतं तस्मै धर्मदा कामाञ्च मुक्तिं दास्याम्यहं ध्रुवम्
इति लब्धवरः सन्तक ब्राहूरिद्धं मुनीश्वराः भगवन् पार्वतीनाथ सर्वापीडप्रदायक इदमेकं प्रार्थितं नो वरं दत्पादपङ्कजे निश्चला परमा भक्तिः सततं भवतु प्रभो इत्युक्तो मुनिशङ्कैस्तु वसिष्ठप्रमुखैः हरः तथा भवतु चेत्युक्त्वा लिङ्गमध्ये तिरोदते अथ सर्वे वसिष्ठाद्या मेरुपार्वास्वासमागतैः मुनिवृन्दैः सन्तुष्टा विश्वेशं लिङ्गरूपिणम् प्रणिबध्य विशेषेण सोस्त्रैरुद्वासुतीरितैः मुक्तिमण्डपमाशाद्य तत्रस्तान् देवदागनान् प्रणम्य च यदान्यायं कुक्कुडानां चतुष्टयं दृष्टाद दक्षिणामूर्तेरुपविश्य च सन्नितौ विविधै वेदवाक्यै च सेदिहासपुराणकैः शास्त्रै च विविधैरन्यैः सर्वोपनिषदां गणैः